तथा समग्रं दहता मनोभवं पिनाकिना भग्नमनोरथा सती निनिन्दरूपं हृदयेन पार्वती प्रियेषु सौभाग्यफला हि चारुता इयेष सा कर्तुमबन्ध्यरूपतां समाधिमास्थाय तपोभिरात्मनः अवाप्यते वा कथमन्यथा द्वयं तथाविधं प्रेम प्रतिष्ठतादृशः निशम्य चैनां तपसे कृतोद्यमां सुतां गिरीश प्रतिसक्तमानसाम् उवाच मीना परिरभ्य वक्षता निवारयन्ती महतो मुनिव्रतात् मनीषिताः सन्ति गृहे हृदैवतास्तपः प्रवत्से क्वचतावकं वपुः पदं सहितभ्रमरस्य पेलवं शिरीषपुष्पं न पुनः पतत्रिणः इति ध्रुवेक्षा मनुषा सती सुतां शशाकमीनान नियन्तुमुद्यमात् क ईप्सितार्थ स्थिरनिश्चयं मनः पयश्च निम्नाभिमुखं प्रतीपयेत्।